मूकपञ्चशती स्तुतिशतकं श्लोकास् 41 to 50। नमस्तानम्रेभ्यः स्तनगरिमगर्वेण गुरुणा ददानेभ्यश्चूडाभरणम् अमृतसिन्धिशिशिरम् सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरिते यशो व्यापारभ्यः सुकृतविभवेभ्यो पशुपते असूयन्ति काचित् मरगदरुचो नाकिमुकुटी कदम्बं चुम्बन्ति चरणनखचन्द्रांशुपटलैः तमो मुद्रां विद्रावयतु मम काञ्चीनिलयना हरोत्सङ्ग श्रीमन् मणिगृहमादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्दाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारे स्तारल्यं मनसि जनयन्ती स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डेर्यश्रीः स्मितरुचिषु तुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्र स्तभकयतु मे काङ्क्षिततरुं दृशामैशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणदिशणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्चीलीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पानद्याः पदहसितपाथोजयुगळे पुराणी पायान्नः पुरमतनसाम्राज्यपदवी दरिद्राणां मध्ये दरदलिततापिञ्च सुषमाः स्तनाभोगक्लान्ताः तरुणहरिणाङ्काङ्कितकचाः हरादीनानाना विबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्तेमा त्वयि मम गिरां देवि मनसो नरीनर्तो प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणाते कामाक्षी भ्रमरसुषमा शिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरीद्वीची नीची करणपटुरास्ये मम सदा पुरस्तान् मे भूयः प्रशमनपरस्तान् मम रुजां प्रचारस्ते कम्पा तटविहृतिसम्पादिनि दृशोः इमां याञ्चामूरीकुरु सपदि दूरीकुरु तमः परीपाकं मत्कं सपदि बुधलोकं च नय माम्।